हरिः ओम् नमः सर्वेभ्यः। भाषापाकः द्वितीयः इत्यस्य वर्गस्य अद्य तृतीयः पाठः। सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। पुस्तके विद्यमानानां लेखानाम् अस्माभिः 12 प्रकरणानि कृतानि। तत्र आदिमं प्रकरणं धातुप्रयोगः इदानीम् अस्माभिः पठ्यमानं वर्तते। तत्र पूर्वस्मिन् वर्गे धातूनां पाठभेदाः इत्यस्य अध्ययनम् अस्माभिः कृतम्। अद्य अग्रे सरामः। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 53 पाठः द्विकर्मकधातूनां विषये विस्तरेण प्रतिपादयति। तत्र भाषापाकः प्रथमः इत्यस्मिन् पुस्तके अपि द्विकर्मकधातूनां विषये केचन अंशाः प्रोक्ताः आसन्। सिद्धान्तकौमुद्याम् अकथितञ्च इत्यस्मिन् सूत्रे 16 द्विकर्मकधातवः कारिकारूपेण निबद्धाः सन्ति। दुहयाच पच दण्ड रुधि प्रच्छि चिब्रुषासु जिमत्मूषां कर्मयुक् स्यादकथितं तथा स्यानीरुकृष्वहाम्. This karika must be memorized by everybody. एते षोडश धातवः द्विकर्मकधातवः इति नाम्ना ज्ञायन्ते। एतेषां सर्वेषां धातूनां तथा च एतेषाम् अर्थे प्रयुज्यमानाः ये अन्ये धातवः तेषाम् अपि कर्मद्वयं भवति, द्वे कर्मपदे भवतः इति अत्र आशयः। यत्र यत्र कर्मद्वयं विद्यते तत्र तत्र एकं प्रधानकर्म इति उच्यते। तस्य नित्यं कर्मसंज्ञा भवति। अपरं गौणकर्म इति उच्यते। एतत् अन्यकारकम् अपि भवितुम् अर्हति, अन्यकारकत्वम् अपि स्वीकर्तुम् अर्हति। यथा गोपालः गां पयः दोग्धि उत गोपालः गाः पयः दोग्धि। अत्र गो इति शब्दस्य कर्मणि अपादाने च प्रयोगः सम्भवति। गाम् इति अपि वक्तुं शक्यते, गाः इति अपि वक्तुं शक्यते। अतः इदं गौणं कर्म। पयस् शब्दस्य तु केवलं कर्मणि एव प्रयोगः। अत्र मुद्रणदोषः पयः इति स्यात्। अतः इदं प्रधानं कर्म। एतत् सर्वं पूर्वस्मिन् पुस्तके भवद्भिः अधीतमेव स्यात्। अद्य अग्रे सरामः। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके अस्मिन् लेखे द्विकर्मकधातूनां विषये अन्या अपि एका कारिका पाठिता वर्तते। तत्र केचन वैयाकरणाः द्विकर्मकधातूनां परिगणनं भिन्नया कारिकया कुर्वन्ति। दुहयाच अर्थरुधिप्रच्छिचिपृशासुजी कर्मयुक् नीरुकृष्मन्थवः दण्डग्रहमुष् पचि कर्मभाक्। अस्यां कारिकायाम् आहत्य 18 धातवः द्विकर्मकरूपेण पाठिताः वर्तन्ते। दुहयाच पचदण्ड इति पूर्वम् अस्माभिः या कारिका दृष्टा तत्र तु केवलं 16 धातवः सन्ति। ते सर्वेऽपि 16 धातवः अस्यां कारिकायाम् अपि वर्तन्ते। इतोपि द्वौ धातू अधिकरूपेण अत्र दृश्येते। तत्र कः भेदः इति चेत्
अस्यां कारिकायां याच तथा अर्थ इति द्वौ धातु पृथग् रूपेण पाठ्येते। वस्तुतस्तु याच इति धातुः तथा अर्थ इति धातुः उभयोः अर्थः समानः एव याच्यायां नो चेत् उपयाच्यायाम् इति उच्यते। अतः दीक्षितस्य आवल्यां केवलम् एकस्यैव धातोः तत्र निर्देशः कृतः अस्ति। किमर्थमिति चेत् तत्र समानार्थकाः धातवः तैः धातुभिः सह एव परिगणिताः सन्ति इति सिद्धान्तः। अतः केवलम् एकस्यैव धातोः परिगणनं तत्र क्रियते चेदपि न दोषाय। अतः तत्र एकः एव धातुः याच इति दृश्यते, अर्थ इति धातुः न दृश्यते, परन्तु अस्यां कारिकायां द्वौ अपि धातु अत्र स्थापितौ दृश्येते। द्वितीयः भेदः तु मुख्यः भेदः। अत्र अस्यां कारिकायां ग्रह इति कश्चन धातुः विद्यते। नवमगणीयः क्र्यादिगणस्य अयं धातुः गृह्णाति इति रूपं भवति। ग्रह उपादाने टु एक्सेप्ट इति धातुः परिगणितः अस्ति। अयं धातुः दीक्षितस्य आवल्यां न विद्यते। अन्ये अपि केचन पण्डिताः अयं ग्रहधातुः वस्तुतः द्विकर्मकः अस्ति इति वदन्ति। किमर्थमिति चेत् तत्र दीक्षितस्य आवल्यां दण्ड इति धातुः विद्यते। दुहयाच पच दण्ड। तत्र दण्ड इति धातोः अर्थः ग्रहधातोः सदृशः एव स्वीक्रियते। यथा तत्र दण्डधातोः किम् उदाहरणं दत्तमस्ति इति चेत् राजा गर्गेभ्यः शतं दण्डयति। The king accepts the 100 coins or something from the Gargas as a punishment. राजा गर्गेभ्यः शतं दण्डयति, नो चेत् राजा गर्गान् शतं दण्डयति इति उभयथा तत्र प्रयोगः कृतः अस्ति। अस्मिन् प्रयोगे दण्ड इति धातुः ग्रह टु एक्सेप्ट इत्यस्मिन् अर्थे एव स्वीकृतः अस्ति, उपयुक्तः अस्ति, प्रयुक्तः अस्ति। अतः दण्डधातोः एव समानार्थकः अयं धातुः। अतः ग्रहधातोः अपि बहुभिः पण्डितैः द्विकर्मकत्वं स्वीकृतम् अस्ति। परन्तु तादृशम् अनुचितम् अस्ति। तत्र विद्यमानः दण्डधातुः दण्डनं पनिश्मेण्ट् इत्यस्मिन् अर्थे प्रयुज्यते, न केवलं ग्रहणम्। अतः तेन दण्डधातुना ग्रहधातोः निर्देशः न भवति इति कैश्चन अन्यैः पण्डितैः मन्यते। अतः तत्त्वबोधिन्याम् अकथितञ्च इत्यस्मिन् सूत्रे ग्रहधातोः एतादृशं द्विकर्मकत्वस्य ग्रहणम् अनुचितम् अस्ति इति निर्देशः कृतः अस्ति। प्रौढमनोरमायाम् अपि ग्रहेः पाठः निर्मूलः बेस्लेस्, ग्रहेः पाठः निर्मूलः इति निर्देशः वर्तते। अनेन प्रकारेण भट्टोजीदीक्षितः तथा च अन्येऽपि बहवः वैयाकरणाः ग्रहधातोः द्विकर्मकत्वं नैव स्वीकुर्वन्ति। अतः ग्रहधातुः द्विकर्मकः नास्ति इत्येव अत्र निर्णयः। अत एव राजा गर्गेभ्यः शतं गृह्णाति इत्येव साधुप्रयोगः राजा गर्गान् शतं गृह्णाति इति प्रयोगः अनुचितः अस्ति। अत्र द्वौ कर्मवाचकौ शब्दौ नैव भवितुम् अर्हतः। अपि च अन्यः कश्चनः भेदः अस्यां कारिकायां विद्यमानाः 18 धातवः
प्रथमायां पङ्क्तौ नवधातवः, द्वितीयायां पङ्क्तौ नवधातवः अनेन प्रकारेण विभाजिताः सन्ति। अस्यां कारिकायां धातवः नव नव इति परिगणिताः सन्ति, परन्तु सिद्धान्तकौमुद्यां धातवः प्रथमायां पङ्क्तौ, चत्वारः धातवः द्वितीयायां पङ्क्तौ अनेन प्रकारेण कर्मणि प्रयोगे जायमानं परिवर्तनम् अनुसृत्य दुह्यादयः धातवः एकस्मिन् गणे, न्यादयः इत्युक्ते नी रू कृष वः इति चत्वारः धातवः अन्यत्र इति विभागः कृतः दृश्यते। अस्मिन्नेव सन्दर्भे अकथितञ्च इति सूत्रस्य भाष्ये भाष्यकारेण केवलम् अष्टौ एव द्विकर्मकधातवः परिगणिताः सन्ति। तत्र भाष्यकारेण नो चेत् वार्तिककारेण दत्ता कारिका एतादृशी विद्यते। दुहि याचि रुधि प्रच्छि भिक्षि चियाम् उपयोगनिमित्तम् अपूर्वविधौ ब्रुवि शासि गुणेन च यत्स च ते तद् अकीर्तितम् आचरितं कविना। अस्याः कारिकायाः अर्थः भवतां पुस्तके न दत्तः अस्ति, अतः इदानीं केवलं झटिति एव स्पष्टीकरोमि। अत्र आहत्य अष्टौ धातवः भाष्यकारेण उक्ताः वर्तन्ते। दुह याच रुध प्रच्छ भिक्ष चीय इति षट् धातवः प्रथमायां पङ्क्तौ, ब्रुव इत्युक्ते ब्रू तथा शास इति अग्रिमायां पङ्क्तौ, एते सर्वेऽपि धातवः अकीर्तितम् आचरितं कविना। कविना इत्युक्ते पण्डितैः, अकीर्तितम् इत्युक्ते अकथितं, यत्र अपरं कर्मपदम् अकथितं विद्यते तादृशेन प्रकारेण परिगणिताः सन्ति। अनेन प्रकारेण अत्र केवलम् अष्टौ एव धातवः वर्तन्ते। तथापि अत्र अस्यां कारिकायां चकारस्य स्थापना कृता अस्ति, अतः अत्र चकारेण अनुक्तानाम् अपि धातूनां समुच्चयः क्रियते। इत्युक्ते भाष्यकारेण केवलम् अष्टौ धातवः उक्ताः सन्ति, दीक्षितेन तु षोडश धातवः उक्ताः सन्ति। अत्र विद्यमानेन चकारेण अन्येऽपि धातवः अत्रैव सन्ति इति पण्डितैः स्वीक्रियते। तत्रैव भाष्ये अग्रे लिखितमस्ति, के पुनः धातूनां द्विकर्मकाः नी वह्योः हरतेश्चापि गत्यर्थानां तथैव च द्विकर्मकेषु ग्रहणं द्रष्टव्यम् इति निश्चयः। इत्युक्ते अस्यां कारिकायाम् अनिर्दिष्टाः अपरिगणिताः नी वह रू एतादृशाः धातवः अपि द्विकर्मकेषु स्वीक्रियन्ते परिगण्यन्ते इति अत्र भाष्यकारस्य आशयः। तथापि अत्र भाष्यकारेण सर्वेऽपि षोडश धातवः न पाठिताः वर्तन्ते। जी धातोः निर्देशः नास्ति, मुष धातोः निर्देशः नास्ति, दण्ड धातोः निर्देशः नास्ति। परन्तु यथा मया उक्तम्, अत्र प्रथमायां कारिकायाम् अपि चकारः अस्ति, भाष्यकारेण उक्तायां द्वितीयायां कारिकायाम् अपि चकारः अस्ति। अनेन प्रकारेण अत्र विद्यमानः चकारः अनुक्तसमुच्चयार्थः स्वीक्रियते। अतः एतेषाम् अवशिष्टानां धातूनाम् अपि परिगणनम् अत्र अवश्यं भवितुम् अर्हति। अनेन प्रकारेण अस्मिन् पाठे
द्विकर्मकधातूनां परिगणनस्य भिन्नाः कारिकाः तासाम् अर्थाः तासां सम्बन्धिनः भिन्नाः विषयाः पाठिताः वर्तन्ते। अत्र भवतां पुस्तके विद्यमानस्य 350-अधिकशततमस्य लेखस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 450-अधिकशततमः पाठः णिजन्तग्रहधातोः द्विकर्मकत्वम् इति। तत्र पूर्वस्मिन् पाठे अस्माभिः ग्रह इति धातुः द्विकर्मकः अस्ति उत नास्ति इत्यस्मिन् विषये भिन्नानि मतानि भेदाः सन्ति इति दृष्टम्। तत्र ग्रहधातोः णिच् प्रत्ययः क्रियते चेत् सः धातुः इदानीं द्विकर्मकत्वं प्राप्नोति वा अस्मिन् विषये अस्मिन् लेखे चर्चा कृता वर्तते। परन्तु तस्मात् पूर्वं णिजन्तप्रयोगस्य तथा च द्विकर्मकत्वस्य कः सम्बन्धः इत्यस्मिन् विषये किञ्चित् आदौ जानीमः। बहुषु स्थलेषु यदा णिच् प्रत्ययः धातोः विधीयते तदा मूलधातोः यः कर्ता सः णिजन्तप्रयोगे कर्मत्वं प्राप्नोति। यथा एकम् उदाहरणं देवदत्तः मन्दिरं याति। देवदत्त गोस् टु द टेम्पल। देवदत्तः मन्दिरं याति इत्यस्मिन् वाक्ये केवलं मन्दिरम् इति एकमेव कर्मपदमस्ति। परन्तु अस्यैव वाक्यस्य णिजन्तप्रयोगः क्रियते। माता देवदत्तं मन्दिरं यापयति। The mother takes Devadatta to the temple or sends Devadatta to the temple. माता देवदत्तं मन्दिरं यापयति इत्यस्मिन् वाक्ये मूलशब्दस्य यत् कर्मपदं मन्दिरं तत्तु कर्मपदम् अस्ति एव, परन्तु तेन सह मूलवाक्यस्य यः कर्ता सः अपि णिजन्तप्रयोगे कर्मत्वं प्राप्नोति। अनेन प्रकारेण कुत्रचित् गतिबुद्धिप्रत्यवसानार्थशब्दकर्मकाणामणिकर्ता सणौ इति सूत्रं विद्यते। तस्मिन् सूत्रे निर्दिष्टाः ये सर्वेऽपि धातवः तेषां विषये मूलधातोः यः कर्ता सः णिजन्तप्रयोगे कर्मत्वं प्राप्नोति। परन्तु एतादृशं ग्रहधातोः विषये न भवति। इत्युक्ते ग्रहधातोः णिच् प्रत्यये कृते ग्राही इति यः धातुः जायते तत्र द्विकर्मकत्वं न दृश्यते। पुत्रः पुस्तकं गृह्णाति इति शुद्धवाक्ये पुस्तकम् इति कर्मपदम्। तस्य प्रयोजकं कुर्मश्चेत् माता पुत्रेण पुस्तकं ग्राहयति इत्यत्र मूलवाक्यस्य यः कर्ता सः कर्मत्वं न प्राप्नोति, अपि तु कर्तरि एव तस्य प्रयोगः क्रियते। अतः यथा सामान्यरूपेण कर्तृपदानां तृतीया विभक्तिः भवति तथैव अत्र तृतीयया प्रयोगः कृतः अस्ति। अतः ग्रहधातोः णिच् प्रत्यये कृते ग्राही इति यद्रूपं भवति तस्य विषये द्विकर्मकस्य प्रयोगः न भवति। तस्य विषये कर्मद्वयं नैव उत्पद्यते इति आशयः। तथापि काव्येषु
कुत्रचित् ग्राहयति इति धातुः द्विकर्मकरूपेण प्रयुक्तः दृश्यते। यथा कालिदासस्य कुमारसम्भवम् इत्यस्मिन् काव्ये अत्र इमेज दर्शिता अस्ति। अयाचितारं न हि देवदेवम् अदृःसुतां ग्राहयितुं शशाक इति प्रथमसर्गस्यैव श्लोकः। अत्र ग्राहयितुम् इति ग्रह धातोः णिजन्तः प्रयोगः अस्ति। तत्र देवदेवं सुतां ग्राहयितुम् अत्र अस्ति देवदेवं सुतां ग्राहयितुम् इत्यस्मिन् प्रयोगे देवदेवं तथा सुताम् इति उभयत्र कर्मकारकं प्रयुक्तं दृश्यते। अस्य श्लोकस्य अर्थः भवतां पुस्तके दत्तः नास्ति, परीक्षार्थम् अपि नैव आवश्यकः। तथापि एकवाक्येन अत्र सन्दर्भम् अर्थम् अत्र वदामि। हिमालयः देवदेवं सुतां ग्राहयितुं न शशाक. Himalaya could not dare or was not able to make Mahadeva accept his daughter. So Deva Devam ityukte Mahadeva, Sutam ityukte daughter. Both these words atra etayoho karmatvam vidyate. वस्तुतस्तु उचितः प्रयोगः देवदेवेन सुतां ग्राहयितुम् इति भवेत्, परन्तु देवदेवं सुतां ग्राहयितुम् इत्येव प्रयोगः अत्र कालिदासेन कृतः वर्तते। कैश्चन अन्यैः कविभिः अपि एतादृशाः ग्राहि धातोः द्विकर्मकप्रयोगाः कृताः सन्ति। केचन वैयाकरणाः तु एते सर्वेऽपि प्रयोगाः अनुचिताः इत्येव वदन्ति। तथापि कालिदासप्रभृतिभिः एतादृशाः प्रयोगाः कृताः वर्तन्ते इति कारणात् एतेषां साधुत्वं पण्डितैः कथञ्चित् विज्ञाप्यते, कथञ्चित् स्पष्टीक्रियते। तत्र पण्डितानां मतान्तराणि सन्ति। माधवीयधातुवृत्तौ अस्मिन् सन्दर्भे अयं श्लोकः दृश्यते। तारेर्ग्राहेस्तथामोचेस्त्याजेर्दापेश्च सङ्ग्रहः कारिकायां च शब्देन सुधाकरमुखैः कृतः। सुधाकरः इति कश्चन वैयाकरणः, सः येषां प्रमुखः सुधाकरमुखैः इत्युक्ते सुधाकरः येषां प्रमुखः ते वैयाकरणाः ग्राहि धातोः द्विकर्मकत्वं स्वीकुर्वन्ति इति आशयः। केवलं ग्राहि धातोः इत्येव न, तारि तृ धातोः णिजन्तः, गृह धातोः णिजन्तः, मुच धातोः णिजन्तः, त्यज धातोः णिजन्तः, दा धातोः णिजन्तः इति केषाञ्चन धातूनाम् अत्र द्विकर्मकत्वस्य आवल्यां सङ्ग्रहः कृतः दृश्यते। एतत् मतं सुधाकरमुखानाम् इत्युक्ते सुधाकरः इति वैयाकरणः येषां प्रमुखः तेषाम् अस्ति, परन्तु इदम् अनुचितं मतम् इति पदमञ्जरीकारः हरदत्तः स्पष्टीकरोति। अतः तत्रैव माधवीयधातुवृत्तौ ग्राहेः इह ग्रहः नैव हरदत्तस्य सम्मतम्। हरदत्तः इत्युक्ते पदमञ्जरीकारः।
अस्यां कारिकायां निर्दिष्टानां धातूनां साधुत्वम् इत्युक्ते द्विकर्मकत्वस्य सन्दर्भे साधुत्वं नैव स्वीकरोति इति आशयः। पदमञ्जरिकारस्य मतेन इत्युक्ते हरदत्तस्य मतेन ग्राहि इति धातुः द्विकर्मकः नास्ति इति आशयः। तर्हि अत्र कालिदासेन कथं ग्राही इति शब्दस्य द्विकर्मकरूपेण प्रयोगः कृतः इति चेत् स्वतन्त्राः कवयः पोएटिक् लिबर्टी कुत्रचित् व्याकरणस्य नियमानाम् उल्लङ्घनं कृत्वा अपि कवयः कृतिं कुर्वन्ति, कवयः प्रवर्तन्ते, स्वतन्त्राः कवयः इति अत्र आशयः। अयमेव विषयः भट्टोजीदीक्षितेन प्रौढमनोरमायाम् अपि उक्तः दृश्यते। ग्रहेः द्विकर्मकत्वं यद्यपि सुधाकरादीनां सम्मतं तथापि बहूनाम् असम्मतम् इति आशयः। अस्मिन् सन्दर्भे केचन अन्ये पण्डिताः भिन्नरूपेण चिन्तयन्ति। तैः किमुच्यते इति चेत् अत्र ग्रहधातुः यदि गत्यर्थकः स्वीक्रियते नो चेत् ग्रहधातोः बुद्ध्यर्थकत्वम् अपि स्वीकर्तुं शक्यते। यथा पुस्तकात् ज्ञानं गृह्णाति इत्यत्र पुस्तके यद् ज्ञानं विद्यते तस्य ग्रहणं बुद्धौ भवति। अतः अयं ग्राही इति धातुः गत्यर्थकः नो चेत् बुद्ध्यर्थकः स्वीक्रियते चेत् गतिबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मकाणाम् अणिकर्ता सणौ इति सूत्रेण तस्य द्विकर्मकत्वम् अवश्यं भवितुम् अर्हति इति तेषाम् इत्युक्ते केषाञ्चन पण्डितानाम् आशयः। अनेन प्रकारेण अस्मिन् लेखे ग्रह धातोः णिजन्तस्य इत्युक्ते ग्राही इति धातोः द्विकर्मकत्वस्य विषये भिन्नानि मतान्तराणि प्रतिपादितानि सन्ति। अत्र भवतां पुस्तके विद्यमानस्य 84 पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 96 पाठः नी रू कृष तथा वह इत्येतेषां चतुर्णां धातूनां विशिष्टानाम् अर्थानां विषये किञ्चित् प्रतिपादयति। तत्र सिद्धान्तकौमुद्यां द्विकर्मकधातूनां या कारिका दीयते तत्र अन्ते नीरूकृष्वहाम् इति चत्वारः धातवः पृथग्रूपेण परिगणिताः सन्ति। तत्र उदाहरणं तु एकमेव दीयते दीक्षितैः। चैत्रः ग्रामम् अजां नयति हरति कर्षति वहति वा। चैत्र name of a person takes a goat to a village. तत्र चैत्रः ग्रामम् अजां नयति इति वक्तुं शक्नुमः, हरति इति वक्तुं शक्नुमः, कर्षति इति वक्तुं शक्नुमः, वहति इति अपि वक्तुं शक्नुमः। अनेन प्रकारेण एतेषां चतुर्णाम् अपि धातूनां प्रापणं टु क्यारि इत्येव सामान्यः अर्थः वर्तते। परन्तु एतादृशं भवति चेत् कश्चन प्रश्नः अत्र उदेति। यदि एतेषां सर्वेषां समानाः एव अर्थाः
तर्हि चतुर्णाम् अपि धातूनां पृथग्रूपेण ग्रहणं किमर्थम् इति प्रश्नः। यथा चुर तथा मुष इत्येतयोः समानः अर्थः, अतः केवलं मुष धातोः ग्रहणं भवति। ब्रू तथा वद उभयोः समानः अर्थः, तर्हि केवलं ब्रू धातोः ग्रहणं भवति। अनेन प्रकारेण यदि अर्थनिबन्धना इयं संज्ञा इत्युक्ते द्विकर्मकत्वम् अर्थम् अनुसरति न हि साक्षात् धातुं, तर्हि नीभयोः अन्यतरः न पठनीयः। द्वयोः कश्चन एकः एव धातुः भवेत्, उभयोः अपि एकार्थकत्वात् इति चेत् यदि एतादृशः प्रश्नः केनचित् क्रियते तर्हि अस्माकं किमुत्तरमस्ति? एतत् तत्त्वबोधिन्यां लिख्यते। तर्हि अस्माकं किमुत्तरमस्ति इति चेत् सत्यम्। यु आर् करेक्ट्। एते चत्वारः अपि धातवः समाने एव अर्थे सन्ति चेत् एकस्यैव परिगणनं पर्याप्तम्। परन्तु भारं वहति, भारं नयति इत्यत्र यदि विलक्षणः इत्युक्ते किञ्चित् भिन्नः, पृथक् पृथक् सूक्ष्मरूपेण भिन्नः अर्थः अनुभूयते, तदा द्वयमपि पठनीयमेव। यदि द्वयोः धात्वोः अर्थयोः मध्ये सूक्ष्मातिसूक्ष्मः अपि भेदः अस्ति, तर्हि तु तयोः पृथग्रूपेण पठनम् उचितमेव। यदि तादृशः भेदः न अनुभूयते तर्हि अन्यतरः न पठनीयः। एकस्य निष्कासनं कर्तुं शक्यते। एकस्य इत्युक्ते तत्र द्वयोः कंपैरिजन कृतम् अस्ति, अतः एकस्य निष्कासनम्। उभयथा अपि लक्ष्यस्य निर्बाधत्वात्, एकेनापि यः अर्थः सः द्वितीयेन भवेत्, अतः एकस्य निष्कासनं भवितुम् अर्हति इति अकथितञ्च इति सूत्रे तत्त्वबोधिन्यां स्पष्टीकृतमस्ति। किन्तु सिद्धान्तकौमुद्यां दीक्षितेन चतुर्णाम् अपि धातूनाम् अवश्यं पृथग्रूपेण परिगणनं कृतम् अस्ति इत्युक्ते एतेषां चतुर्णाम् अपि धातूनां पृथक् पृथक् अर्थाः अवश्यं भवेयुः। तर्हि एतेषां चतुर्णां धातूनां के अर्थाः, तेषाम् अर्थेषु को भेदः इति पृच्छामश्चेत् तस्यैव सूत्रस्य बालमनोरमा व्याख्याने एतेषां चतुर्णाम् अपि धातूनां धात्वर्थः नव्यन्यायभाषायाम् उक्तः वर्तते। What a beautiful statement. दंडोद्यमन मार्गांतर गमन प्रतिबंधन योग्य मार्ग संयोजन रूपः व्यापारः नी धातोः अर्थः. This is Sanskrit even if it appears Greek and Latin. Please take this as an opportunity to step up and understand what real Sanskrit looks like. दंडोद्यमन मार्गांतर गमन प्रतिबंधन योग्य मार्ग संयोजन रूपः व्यापारः नी धातोः अर्थः. कः अर्थः? चैत्रः ग्रामम् अजां नयति इत्यत्र नी धातुः यदा प्रयुज्यते तदा तस्य कः अर्थः भवति इति चेत्, you are carrying that goat, the goat is walking in front of you, you have a stick in the hand, and if the goat deviates from the road, you hit the goat with a stick. It's a signal, it's an indication the goat comes back to the correct road and starts traveling again. Danda udyamana, danda stick, udyamana put in action. Dandodyamana
Margantara, deviation from the road. Margantara gamana pratibandhana, stop that goat from deviating. Yogya marga sanyojana rupa, put it back on the right track. This kind of behavior where you are carrying the goat, carrying in the sense the goat is walking in front of you and is being controlled by a whip or a stick. This is an action where you should use the ni dhatu. Danda udyamana margantara gamana pratibandhana yogya marga sanyojana rupaha vyaparaha नी धातोः अर्थः अग्रिमः धातुः हरति तस्य कः अर्थः इति चेत् वाहकद्वारकः तादृशचलनानुकूलव्यापारः स्कन्धग्रहणादिरूपः हरतेः अर्थः अयमेव चैत्रः ग्रामम् अजां हरति इति वदामश्चेत् तस्य कः अर्थः इति चेत् अस्य चैत्रस्य कश्चन स्वामी बॉस अस्ति तेन स्वामिना अयं चैत्रः आज्ञापितः अतः तस्य आज्ञाम् अनुसृत्य ताम् अजां स्वस्य स्कन्धे संस्थाप्य चलन् अयं चैत्रः अन्यं ग्रामं गच्छति. Because of an order from the boss or order from the master, the Chaitra lifts the goat, puts on the shoulder, and carries to the other town. Vahaka Dwarakaha. Vahaka is the master. He has instructed. Vahaka Dwarakaha तादृशचलनानुकूलव्यापारः स्कन्धग्रहणादिरूपः हरतेः अर्थः. See the difference. Use of a stick versus putting on the shoulder. तृतीयः धातुः चैत्रः ग्रामम् अजां कर्षति. Pulls इति वदामश्चेत् तत्र रज्ज्वाः प्रयोगः क्रियते. You put a rope in the neck of that goat and you pull the goat. Rajju bandhanadina balat chalanam karshati nochet krushehe artha. And finally, if you say chaitraha gramam ajam vahati, तत्र एकं शकटम् अस्ति तस्मिन् शकटे सः चैत्रः अपि उपविशति सः अजः अपि उपविशति नो चेत् सा अजा अपि उपविशति तस्य शकटस्य साहाय्येन तौ उभौ अपि गच्छतः सो शकटादि आरोपणादिरूपः देशान्तरसंयोगानुकूलव्यापारः वहेः अर्थः. See how fine-grained differences have been elaborated using a precise Navya Nyaya language. Memorize these 4 sentences if you can. Danda udyamana margantargamana pratibandhana yogya marga sanyojana rupaha vyaparaha nidhatoho arthaha. वाहकद्वारकः तादृशचलनानुकूलव्यापारः स्कन्धग्रहणादिरूपः हरतेः अर्थः. रज्जुबन्धनादीना बलात् चालनं कृषेः अर्थः. शकटाद्यारोपणादिरूपदेशान्तरसंयोगानुकूलव्यापारः वहेः अर्थः. अनेन प्रकारेण तत्र अकथितञ्च इति सूत्रे बालमनोरमायां एतेषां चतुर्णाम् अपि अर्थाः पृथग्रूपेण उक्ताः वर्तन्ते. अनेनैव प्रकारेण पूर्वस्मिन् वर्गे अस्माभिः द्विशताधिकाः गतौ इति धातवः दृष्टाः. एतेषां सर्वेषाम् अपि सूक्ष्माः अर्थाः भिद्यन्ते. केवलं धातूनामेव न अपि तु पर्यायपदानां विषये अपि इयमेव नीतिः. कोशेषु समानार्थकाः ये शब्दाः सर्वे सन्ति
तेषाम् अर्थे अपि कश्चन सूक्ष्मः भेदः अवश्यं वर्तते। यथा एङ्गर् इत्यस्य कोशे अमरकोशे भिन्नाः समानार्थकाः पर्यायवाचकाः शब्दाः दत्ताः सन्ति। कोप, क्रोध, अमर्ष, रोष इत्यादयः। परन्तु एतेषु चतुर्षु शब्देषु अपि सूक्ष्मः अर्थभेदः विद्यते। कोपः इति शब्दः अन अनुद्भूतावस्थः कोपः इति उच्यते। कोपः इति शब्दः तदा प्रयुज्यते यदा सः क्रोधः एङ्गर् अनुद्भूतावस्थायाम् अस्ति. It has just started inside and it has not come out. अनुद्भुता न उद्भुत अवस्था अनुद्भुतावस्थायां विद्यमानः सः कोपः. As soon as it comes out and you express it using probably an abusive or a harsh language, it becomes krodha. उद्भूतावस्थः विकृतवाक्यप्रयोगादिरूपः क्रोधः. That krodha or that kopa, when it is only for a small amount of time, it is called roshaha. Roshaha iti tatkalikaha kopaha. Amarshaha iti sthiraha krodhaha. Somebody, for example, breaks your pencil, you will be angry for 5 minutes. That is roshaha. Somebody probably causes an accident and damages your car, you're going to be furious. And even if the person says sorry a number of times, you will continue to be furious. Krutaparadheshu sthitaha krodhaha amarshaha. Anena prakarena etesham chaturnaam api shabdanam samanarthakanam eva shabdanam भिन्नाः अर्थाः युष्माकं पुस्तके दत्ताः वर्तन्ते. अत्र भवतां पुस्तके विद्यमानस्य 96-अधिकशततमस्य पाठस्य अध्ययनं समाप्तम्. भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 52-अधिकशततमः पाठः जी इति धातोः वाक्ये कथं प्रयोगः करणीयः इत्यस्मिन् विषये उदाहरणानि ददाति. तत्र अष्टाध्याय्यां जी इति आहत्य धातुद्वयं प्रामुख्येन विद्येते. जी भाषायाम् इति चुरादिः अस्ति, परन्तु तत् त्यजामः. जी जये इति भ्वादौ विद्यते. जी अभिभवे इति अपि भ्वादौ विद्यते. तत्र दृश्यताम् जी जये इति धातुः अकर्मकः अस्ति. तस्य अर्थः टु प्रॉस्पर, टु फ्लरिश इति अस्ति. यद्यपि जी जये इति तत्र उक्तमस्ति, तथापि टु विन् इत्यस्मिन् अर्थे अयं जी धातुः नैव प्रयुज्यते. अत्र अकर्मकः धातुः अस्ति, अस्य कर्मपदं नैव भवितुम् अर्हति. तर्हि अयं जी धातुः कथं प्रयोक्तव्यः इति चेत् यत्र कॉम्पिटिशन इति नास्ति, केवलम् एकस्य विषयस्यैव उत्कर्षः भवेत् इति चिन्तनम् इति विषयः वर्तते. तत्र अस्य जी धातोः प्रयोगः क्रियते. सरलम् उदाहरणं जयतु संस्कृतम्. जयतु संस्कृतम् इत्यस्मिन् वाक्ये विद्यमानः जी इति धातुः अत्र जी जये अयं धातुः अस्ति. अत्र कॉम्पिटिशन नास्ति.
संस्कृतं जयतु इत्युक्ते आङ्ग्लभाषायाः नो चेत् हिन्दीभाषायाः पराभवः भवेत् इति अपेक्षा नास्ति। केवलं संस्कृतस्य उत्कर्षः भवेत् इति आशयः। अतः अत्र जीजये इति अकर्मकः धातुः प्रयुज्यते, तत्र कर्मपदस्य अपेक्षा नास्ति। द्वितीयः धातुः जी अभिभवे इति धातुः तु कॉम्पिटिशन टू विन इत्यस्मिन् अर्थे प्रयुज्यते। सबसे बढ़कर होना, जीतना। संस्कृते न्यूनी भवने टू लूज, न्यूनीकरणे टू डिफीट, उभयोः अर्थयोः अस्य धातोः प्रयोगः भवति। तत्र अयं जी धातुः इत्युक्ते जी अभिभवे इति धातुः कथं प्रयोक्तव्यः इत्यस्मिन् विषये अस्मिन् पाठे केचन विषयाः उक्ताः सन्ति। तत्र जी अभिभवे इति धातुः द्विकर्मकः अस्ति। अत्र अभिभवः इत्युक्ते ग्रहणानुकूलः व्यापारः इति अर्थः स्वीक्रियते। ग्रहणानुकूलः व्यापारः इत्युक्ते किम्? यत्र युद्धं भवति, नो चेत् स्पर्धा प्रवर्तते, तत्र यः कोऽपि तस्मिन् युद्धे स्पर्धायां वा तस्यां जयं प्राप्नोति, सः किञ्चित् गृह्णाति. So, for example, when Ram fought with Ravana, he got over, say, Sita, or he got over Lanka. So, grahananukulah vyaparah iti tatra arthah diyate. तत्र दुह्या च पच इत्यस्यां कारिकायां जी धातोः निर्देशः अस्ति। इदानीमपि धातुपाठे अस्माभिः दृष्टम्। अयं जी धातुः द्विकर्मकः अस्ति। यस्य ग्रहणं भवति तत् प्रधानं कर्म इति उच्यते। यस्मात् ग्रहणं भवति तत् गौणकर्म इति उच्यते। देवदत्तः यज्ञदत्तं जयति, देवदत्तः यज्ञदत्तात् जयति, उभयः उभयथा प्रयोगः संगच्छते। अत्र उदाहरणमपि दत्तमस्ति। प्रधानकर्मणः नित्यं कर्मकारकत्वं, तस्य कर्तरिप्रयोगे द्वितीया विभक्तिः एव भवति। गौणकर्मणः तु कुत्रचित् कर्मकारकत्वं स्वीक्रियते चेत् द्वितीया विभक्तिः, अपादानकारकं स्वीक्रियते चेत् पंचमी विभक्तिः अपि संभवति। अतः देवदत्तः यज्ञदत्तं शतं जयति, देवदत्तः यज्ञदत्तात् शतं जयति इति उभयथा साधुत्वं प्राप्नोति। अनेनैव प्रकारेण भवतां पुस्तके अन्यदपि एकम् उदाहरणं दत्तमस्ति। देवदत्तः प्रतिस्पर्धिनं पदकं जितवान्। He got the trophy from the competitor. देवदत्तः प्रतिस्पर्धिनः पदकं जितवान्। तदेव उदाहरणम्। अत्र प्रतिस्पर्धी, प्रतिस्पर्धिन् इति प्रातिपदिकं, तस्य गौणकर्मत्वम् अस्ति। अतः कुत्रचित् कर्मरूपेण, कुत्रचित् अपादानरूपेण उभयथा तस्य प्रयोगः सम्भवति। तत्र एतम् उदाहरणं स्वीकृत्य युष्माकं पुस्तके काचित् चर्चा प्रवर्तते। तत्र किञ्चित् पश्यामश्चेत् पूर्वस्मिन् उदाहरणे देवदत्तः यज्ञदत्तं शतं जयति इत्यत्र शतं रूप्यकाणि आदौ यज्ञदत्तस्य समीपे आसन्। तेषां ग्रहणं देवदत्तेन कृतम् इति आशयः प्रवर्तते। When we say Devadatta wins 100 from Yajnadatta, the 100 rupees were initially with the Yajnadatta. Those were taken by Devadatta. Parantu तादृशः अर्थः
अस्मिन् द्वितीये उदाहरणे नैव सङ्गच्छते। देवदत्तः प्रतिस्पर्धिनं पदकं जितवान्, नो चेत् देवदत्तः प्रतिस्पर्धिनः पदकं जितवान् इत्यत्र तत् पदकं प्रतिस्पर्धिनः सकाशे नास्ति, अपि तु आयोजकानां सकाशे वर्तते। पदं प्रतिस्पर्धिनः अधीनं नास्ति, आयोजकानाम् अधीनं वर्तते। तर्हि अत्र पदकं जितवान् इति प्रयोगः कथं सङ्गच्छते इति प्रश्नः तत्र पुस्तके कृतः अस्ति। तस्य उत्तरम् अपि तत्र अग्रे दीयते। यद्यपि वस्तुतः तत् पदम् आयोजकानाम् अधीनम् अस्ति, तथापि उभौ अपि स्पर्धकौ एतत् पदं मम एव इति चिन्तयतः, everybody who goes for the competition dreams that the award is theirs. अतः एकेन पदके प्राप्ते सति अन्यस्मात् स्पर्धकात् तस्य निवृत्तिः भवति इति विचिन्त्य अत्र अपादानकारकस्य प्रयोगः साधुत्वं प्राप्नोति। अतः अस्मिन् वाक्ये अपि कर्मद्वयं, नो चेत् एकस्मिन् स्थले अपादानम् अपरस्मिन् स्थले कर्म इति उभयथा सङ्गच्छते। तदेव न, अपि तु केवलं गौणकर्मणः प्रयोगः भवति चेदपि वाक्यं साधु। देवदत्तः प्रतिस्पर्धिनं जितवान्, तत्पदकं प्रतिस्पर्धिनः अस्ति इत्येव मनसि निधाय तस्मात् तस्य ग्रहणं कृतम्, अतः प्रतिस्पर्धिनं जितवान् इति वाक्यं साधुत्वं प्राप्नोति। अनेनैव प्रकारेण जी धातोः अन्यानि अपि वाक्यानि ज्ञेयानि, यथा रामः रावणं जयति, रामः रावणं पराजयते इत्येतानि वाक्यानि सङ्गच्छन्ते। एतादृशम् अस्मिन् लेखे जी धातोः द्विकर्मकरूपेण कथं प्रयोगः करणीयः इत्यस्मिन् विषये किञ्चित् चिन्तनं कृतं प्रवर्तते। अत्र युष्माकं पुस्तके विद्यमानः 25,000-तमः पाठः समाप्तः। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 68,000-तमः पाठः आरभते तथा आरभ्यते इति द्वयोः शब्दयोः प्रयोगस्य विषये ज्ञापयति। तत्र आ उपसर्गपूर्वकः रभ इति धातुः एतयोः मूले वर्तते। आरभते इति रूपम् आ उपसर्गपूर्वकात् रभ इति धातोः लट् लकारस्य प्रथमपुरुषस्य एकवचनस्य रूपम् अस्ति। राभस्ये इति रभधातोः अर्थः शीघ्रीभावः, एक्सैट्मेंट इति अपि अर्थः अस्ति, मोदः इति अर्थः। एतेषु अर्थेषु रभ इति धातुः प्रयुज्यते। तत्र आङ् इति उपसर्गः विधीयते चेत् प्रारम्भः, टु बिगिन् इति अर्थः तत्र जायते। अयं रभधातुः सकर्मकः अस्ति। बहुभिः छात्रैः आरभते तथा आरभ्यते इत्येतयोः शब्दयोः प्रयोगे दोषः क्रियते। अतः अत्र विशेषरूपेण अयं निर्देशः कृतः अस्ति यत् रभ इति धातुः सकर्मकः अस्ति। यः प्रारम्भं करोति सः कर्ता, यस्य प्रारम्भः क्रियते तद् कर्म। उदाहरणानि एतादृशानि। देवदत्तः
कार्यक्रमम् आरभते इति सामान्यः कर्तरिप्रयोगः. देवदत्त starts the program. देवदत्तः इति कर्ता, कार्यक्रमम् इति कर्म, आरभते इति शब्दस्य कर्तरिप्रयोगः अस्ति. अत्र देवदत्तः कार्यक्रमम् आरभ्यते इति न वक्तव्यम्. देवदत्तः कार्यक्रमम् आरभते इत्येव उचितः प्रयोगः. तत्र कार्यक्रमम् इति कर्मपदं नास्ति चेदपि देवदत्तः आरभते इति वक्तव्यम्. देवदत्तः आरभ्यते इति न वक्तव्यम्. कर्मणि प्रयोगे तु आरभ्यते इति प्रयोगः उचितः. देवदत्तेन कार्यक्रमः आरभ्यते, नो चेत् भावे प्रयोगे देवदत्तेन आरभ्यते इति उचितम्. सरलानि एव एतानि वाक्यानि, परन्तु बहुभिः छात्रैः अनवधानेन आरभते इत्यस्य स्थाने आरभ्यते, आरभ्यते इत्यस्य स्थाने आरभते इति प्रयोगः कृतः दृश्यते. अतः अत्र इदं स्पष्टीकरणं दत्तम् अस्ति. कार्यक्रमः आरभते इति न वक्तव्यम्. The कार्यक्रम does not begin anything. Devadatta will initiate the program. So कार्यक्रमः आरभते इति न वक्तव्यम्. देवदत्तः आरभ्यते. Literal translation would be somebody initiates Devadatta. So that's not the intended meaning. अतः देवदत्तः आरभ्यते एतादृशः प्रयोगः अपि अत्र असाधु एव. अनेन प्रकारेण युष्माकं पुस्तके विद्यमानः 68,100तमः पाठः समाप्तः. देवदत्तः कार्यक्रमं प्रारभते इति अपि साधु. प्रारभते आरभते उभयोः अर्थः समानः. अतः आरभते इत्यस्य स्थाने प्रारभते इति वदामश्चेदपि साधु एव. Do we take the karika of 16 dhatus or the shloka of 18 dhatus for dvikarmaka as final? The siddhanta is to take the karika of 16 dhatus. However, grammar is not just about siddhanta. It is about understanding the purva paksha, uttara paksha and their individual thinking about it. अतः अष्टादश धातूनां या कारिका अस्ति सा अपि जनैः पठ्यते, अधीयते. तत्र केचन पंडिताः तस्यापि साधुत्वं प्रतिपादयन्ति, स्वीकुर्वन्ति. सामान्यरूपेण सिद्धान्तरूपेण तु षोडश धातूनां कारिका एव स्वीक्रियते. So there is a question, Ramaha Jalam Nayati. Is this correct? Now I knew somebody is going to ask this. So Ramaha Jalam Nayati ityatra vip iti svikritya tatra tadanam tu naiva kriyate kila. तर्हि रामः जलं नयति इति शब्दः उचित इति वाक्यम् उचितम् अस्ति वा? अवश्यम् उचितम् अस्ति. तत्र चैत्रः अजां नयति इत्यस्मिन् वाक्ये निधातोः व्यापारः कीदृशः इति तत्र स्थापितम् अस्ति. धातूनां व्यापारः बहुविधः भवितुम् अर्हति. अतः रामः जलं नयति इति वाक्यम् अपि उचितमेव. निधातोः नित्यं दण्ड हननम् इत्येव अर्थः नास्ति. दण्डेन हननम् अन्येपि अर्थाः भवितुम् अर्हन्ति. सो तर्हि नीरु इत्यादीनां धातूनां प्रयोगः कथं करणीयः? सर्वेषां धातूनाम् अर्थाः समानाः सन्ति इति उक्त्वा समानरूपेणैव प्रयोगः कर्तुं शक्यते. तत्र एते चत्वारः भिन्नाः अर्थाः एतदेव कारणं दृष्ट्वा दत्ताः सन्ति यत् दीक्षितस्य कारिकायाम् एते धातवः सर्वे पृथक् रूपेण स्थापिताः वर्तन्ते. किमर्थं स्थापिताः वर्तन्ते? तर्हि तत्र
एते सूक्ष्माः भिन्नाः अर्थाः प्रवर्तन्ते इति आशयः। परन्तु अस्माकं प्रयोगे एते चत्वारः अपि धातवः समानरूपेणैव प्रयुज्यन्ते चेदपि तत्र न दोषः। तत्रापि सूक्ष्मः भेदः अस्माभिः अपि स्वीक्रियते किल। कर्षति we usually use it for pulling. Harati we usually use it for say stealing or putting on whatever shoulders and take it. So we do use these kind of minor variations, but it's okay to use them interchangeably at this stage. Now, there is a question which I don't understand, but I will just read it out anyway. It was sent to me privately. We see ikštipau dhatu nirdeshe in the shloka, but not in the karika. Oh, so basically in this shloka, the dhatu nirdesha is done using the ik. In the shloka, the dhatu nirdesha is done using the ik or a shtip pratyaya, but not done in the karika. That's not actually correct. Uh, uh, there is prachi over there, rudhi over there. So you see a mix and match. So atrapi prachi asti, rudhi asti. In the next one also rudhi asti, prachi asti. So you see a mix and match over there. बालकः पुस्तकात् ज्ञानं गृह्णाति. In this vakya, the graha dhatu is not dvikarmaka. So that is correct. So graha dhatu is basically not dvikarmaka. Graha dhatu is basically not dvikarmaka iti eva atra siddhantah. अतः अत्र अस्मिन् वाक्ये द्विकर्मकः नास्ति तत्तु सत्यमेव. Okay, what is my favorite part in this class? Obviously, I mean, I know why this question was asked, but this one, obviously, where did that go? Everybody should just memorize these few lines. It's beautiful. Dandodhyamana margantargamana pratibandhana yogya marga and so on. This, what is this? It is called a Navya Nyaya language. The probably some of you might have studied, some of you when go to advanced classes will study. Dhatvartha is represent using a vyapara and phala. This is how the vyapara is indicated for these four dhatus.